वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। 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 वेदकर्तं नमामि।
चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। चिकित्साशक्तिप्राप्ते च मुक्तः
अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि
चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि। वेदकर्तं नमामि। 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 चिकित्साशक्तिप्राप्ते च मुक्तः
अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि वेदकर्तं नमामि चिकित्साशक्तिप्राप्ते च मुक्तः अस्मि।